पूर्वमन्त्रस्य एकवारं किञ्चित् अवलोकनं कुर्मः। एकादशमन्त्रतः उच्चारणम्। कामस्याप्तिं जगतः प्रतिष्ठाम् कामस्याप्तिं जगतः प्रतिष्ठाम् क्रतोरनन्त्यमभयस्य पारम् तोममहदुर्गायं प्रतिष्ठाम् दृष्ट्वा धृत्या धीरो नचिकेतोऽत्यस्राक्षी तं दुर्दर्शं गूढमनुप्रविष्टम् गुहाहितं गह्वरेष्ठं पुराणम् अध्यात्मयोगाधिगमेन देवम् मत्वा धीरो हर्षशोकौ जहाति एवं पूर्वस्मिन् मंत्रे अध्यात्मयोगाधिगमेन मत्वा इति विशिष्टं पदमेतत्। अध्यात्मयोगः, अध्यात्मयोगस्य व्याख्या भगवता भाष्यकारेण विषयेभ्यः सर्वाणि अपि चेतांसि प्रतिसंहृत्य तेषां सर्वेषां हृदये समाधानम्, आत्मनि समाधानम्, तदेव अस्ति अध्यात्मयोगः। हृदये समाधानम् इत्युक्ते अंतःकरणम् एव हृदयमिति उच्यते। अंतःकरणस्येव भागः चेतः। अतः चेतसः चेतसि समाधानम् इति यदा उच्यते तदा आत्मनि समाधानम् इति अर्थः तस्य अवगन्तव्यः। आत्मनि समाधानम् इति। परन्तु एकेन वाक्येन यद्यपि अर्थबोधः भवति तथापि एतत् एवं सहजतया प्राप्तमिति नास्ति। यतः अध्यात्मयोगस्य प्राप्तिः इति उच्यते। प्राप्तिः इति कथं भवेत्? किमपि प्राप्तुं कश्चन प्रयत्नः भवति, तथैव अध्यात्मयोगस्य प्राप्त्यर्थमपि कश्चन प्रयत्नः आवश्यकः। कीदृशाः प्रयत्नाः भवितुमर्हन्ति अध्यात्मयोगस्य प्राप्त्यर्थं, योगं प्राप्तुम्? एकं तु सहजतया योगमार्गद्वारा पातञ्जलयोगे यथा उक्तम् अष्टाङ्गयोगद्वारा वयं प्राप्तुं शक्नुमः। आदौ यमनियमादीनां ग्रहणं, तदनन्तरम् आसनम्, आसनसिद्धिः, ततः प्राणायामाः, प्राणायाम अनन्तरं प्रत्याहारादयः। एवं कृत्वा शनैः मनसः, बुद्धेः, चेतसः आत्मनि समाधानम् इति अन्ततो गत्वा ध्यानम् इति। एवं
ध्यान स्थिति ही या प्राप्यते सा स्थिति एव अस्ति अध्यात्म योगः। अर्थात तदेकेन वाक्येन अत्र किमुक्तं, विषयेभ्यः चेतसः आत्मानं प्रति आनयनं, मनः विषयेषु यत्र तत्र अटति गच्छति तत्र न गच्छेत् तथा प्रयासः। इत्युक्ते मनसि अस्माकं नियन्त्रणमस्ति, बुद्धौ अस्माकं नियन्त्रणमस्ति, बुद्धिः तदनुसारं चिन्तयति, मनः तदनुसारं वर्तते। एवं एषा या स्थितिः भवति सा स्थितिः उच्यते अध्यात्मयोगाधिगमः। अध्यात्मयोगस्य अधिगमः प्राप्तिः इति। अध्यात्मयोगस्य प्राप्तिः यदा भवति तदा एव अग्रे अन्यत् सर्वं संभवति। अर्थात अध्यात्मयोगस्य प्राप्त्यनन्तरं यदा एषा स्थितिः प्राप्ता, एतदर्थम् इत्युक्ते ज्ञानप्राप्त्यर्थम् यत् प्राप्तुम् अस्माकम् एतानि प्रयत्नानि आसन् तदर्थम्। अन्यमार्गः अपि अस्ति। अन्यमार्गः कः इत्युक्ते तत्र गत्वा अपि एतत् सर्वं प्राप्तुं शक्यते एव। यथा योगाचार्यं प्राप्य आसनादिकं सर्वं वयं प्राप्तुं शक्नुमः, पठितुं शक्नुमः, ज्ञातुं शक्नुमः। तथैव यदि कश्चन गुरुः अस्ति तर्हि सः स्वयं योगी अपि अस्ति, योगाचार्योऽपि अस्ति, शास्त्राणि अपि जानाति, वेदान्तं जानाति। अतः सः अपि तदनुसारेण तया रीत्या तया पद्धत्या एतत् सर्वं बोधयति, पाठयति। आहत्य तात्पर्यं किमस्ति, अत्र कश्चन उपदेशकः, आचार्यः, गुरुः अपेक्षितः भवति। अतः गुरुशरणाधिगमनं, गुरुशरणं तत्र प्राप्य एतत् संभवति। एतदर्थमेव उच्यते अध्यात्मयोगाधिगमेन। अर्थात गुरुशरणागतिः अस्माकं मनसः तादृशः स्वभावः अपि, यदर्थं भगवद्गीतायां भगवान् श्रीकृष्णः वदति तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। अर्थात सेवा, शुश्रूषा, सेवा अर्थात गुरुसेवा, प्रणिपातः अर्थात गुरूणां पुरतः गुरुशरणागतिः, परिप्रश्नः अर्थात अस्माकं संशयानां पृच्छा तत्र अवगन्तुं तदर्थं प्रयासः। एवम् एते उपायाः भवन्ति। तदेव उक्तं तत् प्राप्य, अर्थात एवं अध्यात्मयोगाधिगमः सन् सः जिज्ञासुः मुमुक्षुः गुरोः शरणं प्राप्नोति, गुरुः तम् उपदिशति। यदा उपदिशति तदा अर्थात श्रवणादि माध्यमेन सः तद्भावं ब्रह्मभावं प्राप्नोति इति सूचयितुम् अग्रिममन्त्रः यमराजमुखेन श्रुतिः स्वयमेव वदति। अग्रिममन्त्रं पश्यामः। एतच्छ्रुत्वा सम्परिगृह्य मर्त्यः प्रवृह्य धर्ममणुमेतमाप्य तमोदते मोदनीयगुं हि लब्ध्वा विवृतगुं सद्मनचिकेतसं मन्ये।
वदामः। श्रुत्वा मर्त्यः समोदते पदच्छेदं पश्यामः। एतत् श्रुत्वा संपरिगृह्य मर्त्यः प्रवृह्य धर्म्यम् अणुम् एतम् आप्य सः मोदते मोदनीयं हि लब्ध्वा विवृतं सद्म नचिकेतसं मन्ये इति पदच्छेदः। अन्वयं पश्यामः एकवारं। मर्त्यः एतत् श्रुत्वा संपरिगृह्य धर्म्यम् अणुम् एतं प्रवृह्य अथवा धर्म्यम् अणुम् प्रवृह्य एतम् आप्य एवमपि कर्तुं शक्नुमः। सः मोदनीयं हि लब्ध्वा मोदते विवृतं सद्म नचिकेतसं मन्ये इति अन्वयक्रमः अस्ति। एकवारं सर्वेषां शब्दानाम् अर्थं पश्यामः। मर्त्यः मर्त्यः इत्युक्ते मरणधर्म मनुष्यः मनुष्यस्य कृते अथवा प्राणिनां कृते, परन्तु उपनिषद् सर्वेषां प्राणिनां कृते नास्ति, मानवानां कृते सहजम्। मृत्युलोके वर्तमानाः सर्वे मर्त्याः इति उच्यन्ते। मरणधर्माः अर्थात येषां जन्म भवति मरणं च भवत्येव, ते मरणधर्माः इति उच्यन्ते। मर्त्यः आहत्य सामान्यः अर्थः कः? मनुष्यः इति। मर्त्यः मनुष्यः। एतत् श्रुत्वा इति अस्ति, अतः एतत् एतत् इत्युक्ते एतत् अर्थात आत्मतत्त्वं यदस्ति, एतत् आत्मतत्त्वं श्रुत्वा श्रुत्वा अर्थात आकर्ण्य संपरिगृह्य सम्यक् उपादाय सम्यक् प्राप्य इत्यर्थः। धर्म्यं धर्म्यम अर्थात धर्मादनपेतम अर्थात धर्मयुक्तम, धर्मादनपेतम अर्थात धर्मयुक्तम अथवा धर्मोपेतम वा इति वक्तुं शक्नुमः। धर्मसहितं धर्मयुक्तम इत्यर्थः। अणुम अणुम अर्थात सूक्ष्मम, एतम आत्मानम, आप्य आप्य अर्थात प्राप्य, सः सः इत्युक्ते पूर्वम् उक्तायः मर्त्यः, सः मर्त्यः मनुष्यः। मोदनीयं मोदनीयं मुद प्रसन्नतायां हर्षे धातु अस्ति, अतः हर्षणीयं मोदनीयं हर्षणीयं। लब्ध्वा हि अर्थात लभ प्राप्तो धातु अस्ति, प्राप्य ही। मोदते मोदते अर्थात हर्षमुपैति आनंदं प्राप्नोति, मोदते हर्षमुपैति। विवृतम विवृतम अर्थात अपावृतम उद्घाटितम इत्यर्थः। अपावृतम उद्घाटितम। सद्म सद्म इत्युक्ते भवनम। नचिकेतसम अर्थात नचिकेता तम। यदि शब्दद्वयं मेलयामः सद्म नचिकेतसम तर्हि प्राप्त ब्रह्म भवनम इत्यर्थः।
अर्थात यह भवनं ब्रह्म भवनं प्राप्तवान् अस्ति सः नचिकेता इति सद्म नचिकेतसम् अर्थात प्राप्त भवनं नचिकेतसम् इत्यर्थः। मन्ये अर्थात किम निमित्तं मन्ये मोक्षार्थम ब्रह्म भवनम प्राप्त ब्रह्म भवनम अर्थात यह ब्रह्म सद्म ब्रह्म भवनम प्रविष्टवान एव अस्ति अर्थात मोक्षम प्रविष्टवान मोक्षम प्राप्तवान इत्यर्थः। एवं मोक्षार्हः नचिकेताः त्वम् असि इत्यर्थः। एवं प्रतिपदमर्थः अभवत्। इदानीं वयं सामान्यम् एतस्य मन्त्रस्य एकवारम् अर्थं पश्यामः, अनन्तरम् अग्रे गच्छामः। मनुष्यः प्रत्येकमपि मनुष्यः गुरुम् अधिगत्य गुरुं प्राप्य यदा गुरुसमीपं गच्छति तत्र गत्वा गुरुम् अधिगत्य वेदांत श्रवणं करोति, उपनिषत् श्रवणं करोति। उपनिषत् किं श्रावयति? आत्मनः स्वरूपं, परमात्मनः स्वरूपं, ब्रह्मणः स्वरूपम् इत्येव श्रावयति उपनिषत्। अतः तत् श्रुत्वा एतदात्मतत्त्वं श्रुत्वा इत्यर्थः। सः किं करोति? तत् श्रुत्वा सम्यक् ग्रहणं करोति। गृहीत्वा सः तद्विषये सम्यक् मननं करोति। यदात्मतत्त्वम् एकवारं शृणोति, श्रुत्वा तस्य बोधः भवति। बोधः इत्येव उच्यते ग्रहणम्, अर्थात् तत् ज्ञानं प्राप्नोति। पुनः यत् ज्ञानं प्राप्तमस्ति तदेव तदनुसारं वारं वारं तद्विषये चिन्तयति, मननं करोति। किमर्थं? यतः संशयाः भवन्ति, संशय निराकरणाय मननक्रिया अस्ति। अतः मननं करोति वारं वारं। शास्त्राणि किं वदन्ति, गुरवः किं वदन्ति, अस्माकं कः अनुभवः, एतत्त्रयं यदा एकस्यां पङ्क्तौ आनयामः तदा तत्र कश्चन भेदः दृश्यते। शास्त्राणि यत् वदन्ति गुरवः तदेव वदन्ति, परन्तु मम अनुभवः किञ्चित् भिन्नः अस्ति। यदा मम अनुभवः भिन्नः अस्ति तदा शास्त्रकथनं गुरोः कथनं यदि समानम् अस्ति, शास्त्रकथनं गुरोः अनुभवः यदि एकसमानः अस्ति, तर्हि मम चिन्तने, मम मनने, मम अनुभवे कश्चन दोषः, काचित् त्रुटिः। अतः तस्य निराकरणाय पुनः वारं वारं चिन्तनं करोति। आवश्यकं चेत् गुरुं पृच्छति, गुरुः समाधानं वदति, पुनः विचारं करोति। एवं अन्ततो गत्वा तेन मननेन चिन्तनेन तस्य स्थितिः पुनः संशयरहिता भवति। एवं सः निस्संशयः सन् किं करोति? सम्यक्तया प्रवृह्य अर्थात विचारं कृत्वा आत्म अनात्म विवेकं कृत्वा, इत्युक्ते देहः, इन्द्रियाणि, मनः, बुद्धिः एतत् सर्वम् अनात्म अंतर्गतम्, अहम् इति चैतन्यमिति आत्मा इति तस्य स्वस्य बोधः भवति। एवं सम्यक् प्रवृह्य अर्थात विवेकं कृत्वा एतत् यत् धर्म्यम् आत्मानम् अस्ति तदात्मानं सः प्राप्नोति। यदा प्राप्नोति तदा तस्य फलं किम्? आप्य प्राप्य तस्य किं फलं भवति? सः मोदते। कथं मोदनीयं हि लब्ध्वा? आत्मतत्त्वमेव तादृशमस्ति। यतः वयं जानीमः
आत्मनः स्वरूपकथनस्य तृतीयं पदमस्ति आनन्दस्वरूपः, सुखस्वरूपः आत्मा। अतः आनन्दस्वरूपम् आत्मानं प्राप्य यदि स्वरूपमेव अस्ति, यथा शर्करायाः स्वरूपमेव मधुरमस्ति, अतः यदि स्वरूपमेव स्वस्य स्वरूपं मधुरमिति यदा जानाति प्राप्नोति, तदा सदा सर्वदा मधुरमेव तिष्ठति, अथवा मध्ये किंचित् कालम् आम्लमपि भवति, किंचित् कालं लवणमपि भवति, न शक्यते एव। यदि स्वरूपमेव तथा अस्ति तर्हि स्वरूपतः तस्मिन् स्वरूपे आनन्दस्वरूपे मोदते इति उक्त्वा सामान्य जनानां कृते सर्वेषां कृते यः कश्चन एवं अध्यात्म योगादिगमेन एतत् सर्वं श्रुत्वा, अर्थात उपनिषत् श्रवणं कृत्वा वेदांत श्रवणं कृत्वा गुरोः प्रसादात् उपदेशं प्राप्य सः तद् विषये सम्यक् विवेकं करोति, विवेचनं करोति, अनन्तरं आत्मानात्म पृथक्करणं विवेचनं कृत्वा स्वस्मिन् सः स्वस्वरूपं प्राप्नोति, स्वस्मिन् तिष्ठति, आत्मानं प्रविशति इत्यर्थः। तत् सः प्रवेशः एव किमुच्यते? ब्रह्म भवन प्राप्तिः। अर्थात् ब्रह्म सद्म इत्युक्ते भवनं, ब्रह्म भवनं, ब्रह्म भवनम् इत्युक्ते ब्रह्मवित् ब्रह्म एव भवति, सः ब्रह्मस्वरूपं प्राप्नोति, ब्रह्मवित् भवति, ब्रह्म एव भवति। एवं भवति हे नचिकेतः, भवति अहमेतान् सर्वान् गुणान् पश्यन्नस्मि इति यमराजः वदति नचिकेतसं प्रति। नचिकेतसं त्वाम् अहं मन्ये। किं मन्ये? विवृतं सद्म, अर्थात भवान् कीदृशः अस्ति? ब्रह्मणः यत् विस्तृतम् उद्घाटितं भवनमस्ति, तस्मिन् भवने भवान् प्राप्तवान् अस्ति, एतादृशं भवन्तमहं मन्ये। अर्थात यद्यपि अहम् इतः परम उपदेशं करिष्यामि, यमराजस्य कथनमस्ति, यमराजः इतः परम उपदेशं करिष्यति, अनन्तरं तस्य ज्ञानं भविष्यति, अनन्तरं सः ब्रह्मज्ञानी भवेत्, परन्तु निश्चयेन भवान् ब्रह्मज्ञानी अस्ति। किमर्थं? यतः भवतः लक्षणानि तथा सन्ति, गुणाः तथा सन्ति। अहम् एकवारं वदामि चेत् भवान् निश्चयेन जानाति एव। यतः गुरुः तादृशः अस्ति, शिष्योऽपि तादृशः अस्ति, अतः भवतः उत्तीर्णतायां सन्देहः नास्ति इत्यर्थः। भवान् तत् प्राप्नोति एव। एवम् अर्थं सूचयितुं ब्रह्म विवृतं सद्म नचिकेतसं मन्ये। विवृतम् इत्युक्ते तद् विवृतं ब्रह्म, ब्रह्म सद्म ब्रह्म भवनं भवान् प्राप्तवान् एव अस्ति, प्रविष्टवान् एव अस्ति तस्मिन् इति मम कथनस्य अभिप्रायः। अर्थात भवान् निश्चयेन तत् प्राप्स्यति। यस्य कृते 100% अस्माकं निर्णयः भवति, अर्थात ग्यारंटी अस्ति एषः प्राप्नोति एव, तस्य कृते वयं किं वदामः? भवान् प्राप्तवान् एव अस्ति, गच्छतु। अर्थात एतत् कार्यं जातमेव अस्ति, गच्छतु। तथैव यमराजः अपि नचिकेतसं प्रति वदति, भवान् प्राप्तवान् एव अस्ति, शृणोतु इति उक्त्वा सः अग्रे वदिष्यति। परन्तु कथमिति एकवारं भाष्यं पश्यामः, अनन्तरम् अग्रे गच्छामः। किंच किंच एतदात्मतत्त्वम् एतदात्मतत्त्वं यदहं वक्ष्यामि यदहं यदहं वक्ष्यामि वक्ष्यामि तत् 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 श्रुत्वा श्रुत्वा
आचार्य प्रसादात् सम्यगात्मभावेन आचार्य प्रसादात् सम्यगात्मभावेन आत्मभावेन परिगृह्य उपादाय उपादाय मर्त्यः मरणधर्मा मरणधर्म धर्मादनपेतं धर्म्यं धर्मादनपेतं धर्म्यं प्रवृह्य उद्यम्य पृथक्कृत्य शरीरादेः अणुं सूक्ष्मम् अणुं सूक्ष्मम् एतम् आत्मानं तम् आत्मानं आप्य प्राप्य आप्य प्राप्य सः मर्त्यः विद्वान् सः मर्त्यः विद्वान् मोदते उदते मोदनीयं हर्षणीयम् आत्मानं लब्ध्वा मोदनीयं हर्षणीयम् आत्मानं लब्ध्वा तदेवं विधं ब्रह्मसद्म भवनं तदेव विधं ब्रह्म भवनं नचिकेतसं त्वाम् अचिकेतसं प्रत्यपावृतद्वारम् प्रत्यपावृतद्वारं विवृतम् अभिमुखीभूतम् अभिमुखीभूतं मन्ये मन्ये मोक्षार्हं त्वां मन्ये इत्यभिप्रायः मोक्षार्हं त्वां मन्ये प्रायः किंच अर्थात इतोपि यमः वदति एतदात्मतत्त्वम् एतदात्मतत्त्वम् अर्थात यदहं वक्ष्यामि इत्युक्ते यत् भवान् पृष्टवान् भवतः यः प्रश्नः तस्य प्रश्नस्य उत्तरम् अर्थात तृतीयं वरं मया यद् दातव्यमस्ति तत् यदहं वक्ष्यामि वदिष्यामि तत् श्रुत्वा अर्थात तत् ग्रहणेन तत् प्राप्य तत् श्रुत्वा इत्युक्ते एवमेव श्रवणं न संभवति आचार्यस्य कृपा भवति आचार्यः तत् श्रावयति पुनः तत् यथा गृहीतं भवतु तथा तस्य आचरणम् इत्यादिकमपि कारयति येन सः तत् अवधारयितुं बोद्धुं समर्थः भवति अतः अत्र भगवता भाष्यकारेण उच्यते भाष्यकारः वदति आचार्य प्रसादात् सम्यक् भावेन परिगृह्य संपरिगृह्य सम उपसर्ग पूर्वकं परिगृह्य अस्ति सम्यक् परिगृह्य कथम आचार्य प्रसादात् आचार्यस्य कृपया गुरोः कृपया सम्यक् आत्मभावेन परिगृह्य सम्यक्तया अर्थात तद् यत् आचार्येण उक्तं ब्रह्मात्म चैतन्यं तद् अहमेव अस्मि इति आत्मभावः अतः शिष्यः वदति अहं ब्रह्मास्मि यदा आचार्यः वदति तत्त्वम् असि श्रुतिः यदा वदति तत्त्वम् असि आचार्यः शिष्यं बोधयति तत्त्वम् असि तदा आचार्यः यत् बोधयति तत् ज्ञानं प्राप्य शिष्यः किं वदति तदा वेदाः श्रुतयः वदन्ति आचार्य प्रसादात् तत् प्राप्य संपरिगृह्य आत्मभावेन प्राप्य शिष्यः किं वदति अहं ब्रह्मास्मि इति वदति अतः तदेव उच्यते तदात्मभावेन
परिगृह्य, परिगृह्य इत्युक्ते उपादाय प्राप्य इत्यर्थः। कः मर्त्यः इत्युक्ते मरणधर्माः, मरणधर्म, मर्त्यः मरणधर्मा एकवचने। किं प्राप्नोति, किमुपादाय, किं तदात्मतत्त्वं, कीदृशमस्ति, तदस्ति धर्म्यम। धर्म्यम इत्युक्ते धर्मादनपेतम, अर्थात धर्मात् वही नास्ति, धर्मांतर्गतमेव। अनपेतम इत्युक्ते धर्मांतर्गतम धर्म्यम, धर्मांतर्गतम धर्म्यम इत्युक्ते तदेव आत्मतत्त्वम् एव, तदेव अस्ति धर्मः, तदेव प्राप्तव्यः भवति। अतः सामान्यतः शास्त्रेषु उच्यते अयं तु परमो धर्मः यद्योगेनात्मदर्शनम् इति शास्त्रेषु उच्यते। अयमेव परमधर्मः। कः परमधर्मः? यत् योगेन, योगेन किम्? आत्मदर्शनम्, अर्थात अध्यात्म योग द्वारा आत्मनः प्राप्ति ही आत्मनः दर्शनम एव धर्मः इति। अयं तु परमः धर्मः। अन्येऽपि धर्माः सन्ति, परन्तु एषः परमधर्मः अस्ति। एतदर्थं परमपुरुषार्थः इति उच्यते। ब्रह्मज्ञानमेव परमपुरुषार्थः अस्ति, तेन संसारात् मुक्तिः सम्भवति, नान्यथा इति। अतः धर्म्यादनपेतं धर्म्यम् इत्यर्थः। तत् प्रवृह्य, प्रवृह्य अर्थात तस्मिन् विषये सम्यक् इतोपि प्रयासः अपेक्षितः अस्ति। आचार्य कृपया यत्किमपि शृणोति तत्र यदि संशयाः सन्ति, संशयानां निराकरणं, पुनः अहम् इति देहसहितमस्ति, तदा तेन तदनुसारं विवेकः करणीयः। नाहं देहः, नाहं बुद्धिः, नाहं मनः इति सर्वं तत्र विवेकार्थं कश्चन प्रयत्नः आवश्यकः अस्ति। अतः प्रवृहि अर्थात उद्यम्य, तदर्थमेव भगवता किमुच्यते? पृथक् कृत्य, अर्थात अत्र अध्यास कारणात् आत्मनः अनात्मनः द्वयोः एकीकरणमस्ति। अतः आत्म अनात्मनोः पृथक्करणं करणीयं भवति। कथं तदा? भगवान् भाष्यकारः स्वयं वदति शरीरादेः। आदिपदेन शरीरम् इति एकम्, आदिपदेन मनः इन्द्रियाणि, मनः बुद्धिः इत्यादिभिः अणु अर्थात सूक्ष्मम् एतत् परमाणु, परमाणु परमसूक्ष्मं परमात्मानं परमात्मतत्त्वम् एतम् आत्मानम् आप्य प्राप्य विवेकद्वारा सह मर्त्यः विद्वान् भवति, अर्थात आत्मज्ञानी भवति। अहं ब्रह्मास्मीति बोधः भवति। अहं ब्रह्मास्मीति बोधद्वारा तस्य ब्रह्मज्ञानस्य फलं किमस्ति? मोदते। कथं? यत् प्राप्तवान् अस्ति तत् मोदनीयमस्ति। बालकस्य हस्ते यदि चाकलेहः स्थाप्यते तदा चाकलेहस्य गुणः कः? माधुर्यं खलु? चाकलेहस्य गुणः माधुर्यं, मधुरता अस्ति। मधुरं प्राप्य बालकस्य मनः अपि मधुरं भवति खलु? हस्ते चाकलेहं दृष्ट्वा बालकः रोदनं करोति वा, हास्यं करोति, हसति, मोदते वा? रोदते वा मोदते वा? मोदते। यदि एकं सामान्यं मोदकमपि प्राप्य मनुष्यः मोदते, यदि स्वरूपमेव यस्य तत्स्वरूपं प्राप्नोति चेत् तदा सदा सर्वदा प्रसन्नः एव। अतः मोदनीयं हर्षणीयम् आत्मानं लब्ध्वा मोदते।
तदेवं विदं ब्रह्म सद्म। हे नचिकेतः, इदानीं नचिकेतसः विषये यमराजः वदति तदेवं विधम्। एवं विधम् इत्युक्ते मोदनीयम्। एवं विधम् अर्थात एवं प्रकारम्। एवं प्रकारं किम्? मोदनीयम्, आनन्दप्रकारम्, आनन्ददायकम्। एतादृशं मोदनीयं यत् आत्मतत्त्वमस्ति तदात्मतत्त्वं तत् ब्रह्म सद्म। अर्थात इदानीं भवान् ब्रह्म भवनं ब्रह्म सद्म प्रति प्रवेशं कृतवान् एव अस्ति। यद्यपि प्रवेशं करिष्यति, प्रवेशं कृतवान् एव अस्ति। अतः ब्रह्म सद्म, सद्म इत्युक्ते भवनं, ब्रह्म भवनं। नचिकेतसं त्वाम्, अर्थात हे नचिकेतः त्वं ब्रह्म सद्म ब्रह्म भवनं प्राप्तवान् अस्ति। अर्थात भवान् कीदृशः अस्ति? प्राप्त ब्रह्म भवनः। ब्रह्म भवनं प्राप्तं येन सह प्राप्त ब्रह्म भवनः। एतादृशः त्वम्, अर्थात ब्रह्म ज्ञानं भवान् प्राप्तवान् एव अस्ति इति, भवान् प्राप्तवान् एव अस्ति इति त्वां, हे नचिकेतः त्वां, त्वाम् इत्युक्ते त्वां प्रति अपावृतद्वारं, ब्रह्मणः द्वारम् अपावृतमस्ति। यथा साधकः प्रार्थनां करोति, भवन्तः पठितवन्तः सन्ति, यदि मन्त्रः स्मरणे अस्ति चेत् द्वारं प्रार्थते, सूर्यनारायणं प्रति प्रार्थनां करोति। हे सूर्यनारायण, हे प्रभो, इदानीम् अहम् आगच्छन् अस्मि, भवतः एतद् यत् मुखं पिहितमस्ति तद् मुखम् उद्घाटयतु, येन अहं प्रवेशं कर्तुं शक्नुयाम। अर्थात अत्र तु किमस्ति? भवान् तत् प्राप्तवान् एव अस्ति, प्रविष्टवान् एव अस्ति इत्यर्थः। एवं प्राप्त ब्रह्म भवनम् इत्युक्ते तस्य तत् द्वारम् अपावृतम् एव अस्ति। अपावृतम् एव अस्ति इत्युक्ते विवृतम्, विवृतं संवृतम् इति शब्दाः केचन व्याकरणेषु अपि आगच्छन्ति, पठितवन्तः स्युः। विवृतम् अर्थात यथा एतद् पिहितमस्ति, पिहितमेव यदा उद्घाटितं भवति तदा विवृतम् इति उच्यते। अर्थात पूर्णतः उद्घाटितमस्ति, अभिमुखीभूतम् इत्यर्थः। अर्थात भवान् इदानीं ब्रह्मद्वारं प्राप्तवान् अस्ति, भवतः कृते ब्रह्मद्वारस्य उद्घाटनमपि जातमस्ति। इदानीं भवान् निश्चयेन भवनं प्रविष्टवान् इति अहं मन्ये। मन्ये इत्युक्ते मोक्षार्हं त्वां मन्ये इत्यभिप्रायः। भवतः विषये नास्ति अत्र किञ्चिन्मात्रमपि सन्देहः इत्यर्थः। अस्तु, एतावत् सर्वं वदति यमराजः। कदारभ्य वदति? प्रश्नः कदासीत् नचिकेतसः प्रश्नः, परन्तु प्रश्नस्य उत्तरम् इतोपि न प्राप्तं। कदाचित् त्वम् एतादृशः, कदाचित् त्वम् एतादृशः, कदाचित् त्वम् एतादृशः। इदानीमपि किं वदति? भवान् अहं वदिष्यामि, भवान् प्राप्तवान् एव अस्ति, प्राप्स्यति एव इति सर्वं वदन्नेव अस्ति। निरन्तरं यमराजः सततं विविधरीत्या कदा आरभ्य नचिकेतसः प्रशंसां करोति, आत्मनः विषये वर्णनं सर्वं कुर्वन् भवति। आत्मनः वर्णनं करोति, परन्तु आत्मनः स्वरूपं न वदति, इतोपि न उक्तवान्। आत्मज्ञानम् आत्मा एवम् इति एवं आत्मानं प्राप्य अवगत्य एवम् इति सर्वं वदन् अस्ति। अर्थात् इदानीं
आत्मनः स्वरूपं कृपया वदतु। एतत् सर्वं बहु अभवत्, पर्याप्तमस्ति। यदा कश्चन जिज्ञासु भवति, प्रश्नं करोति, तदा सः स्वस्य प्रश्नस्य उत्तरं श्रोतुम् उत्सुकः भवति। तद्विषये भवान् यावदपि वदतु, तत् प्रश्नस्य उत्तरम् इति वदतु शीघ्रं। तद् तथैव अत्र नचिकेतसः अपि स्थितिः अस्ति। सः उत्सुकः अस्ति तदेव श्रोतुम् इति। अतः सः तद् पुनः स्पष्टतया, एवं तु वक्तुं न शक्यते, अरे किं भोः, कदा आरभ्य भवान् एतदेव वदति, इदानीं प्रश्नस्य उत्तरं वदतु भोः, एवं तु वक्तुं न शक्यते। यमराजः अपि आचार्यः अस्ति, गुरुः अस्ति, ईश्वरः अस्ति। अतः सः पुनः किञ्चित् उत्तमशब्दैः यमराजं प्रति सः प्रार्थयति। किमिति सर्वं स्मारयति। किं पूर्वं पृष्टमासीत् नचिकेतसा, स्मर्यते? येयं प्रेते विचिकित्सा मनुष्ये इति सर्वं पृष्टवान् आसीत्। तत्र मरणान्तरम् आत्मा शिष्यते न वा इति प्रश्नः आसीत्। स्थूल सूक्ष्म शरीराभ्याम् आत्मा पृथग् वा तदेव वा इति तस्य आशयः आसीत् प्रश्नस्य। पृथक् चेत् तस्य स्वरूपं किम् इत्येव प्रश्नस्य आश्रयः आसीत्। अतः तदेव इदानीं सः स्पष्टतया स्वस्य प्रश्नस्य पुनः स्मारणं कारयति। यत् पृष्टवान् आसीत् तदर्थमेव स्वाभिप्रायं पुनः स्पष्टतया वदति एषः। इत्युक्ते प्रश्नमेव पुनः स्मारयति किञ्चित् सम्यक्तया। तस्य तात्पर्यं किमस्ति? मरणानन्तरम् आत्मा शिष्यते न वा इत्यादि ये प्रश्नाः आसन्, तत्सन्दर्भम् इदानीम्। अतः तत्र सः एतत्तु जानाति यत् आत्मा देहात् पृथक् अस्ति। सोऽपि शास्त्रं पठितवान् अस्ति। अतः देहात् पृथक् अस्ति चेत् अनन्तरं किम् इत्येव तस्य प्रश्नः आसीत्। अनन्तरं गच्छति चेत् कुत्र गच्छति, अस्ति चेत् कथं कुत्र इत्यादि तस्य प्रश्नाः आसन्। एवं सूक्ष्मशरीरदृष्ट्या स्थूलशरीरदृष्ट्या तत्सर्वं तस्य यः प्रश्नः तदेव इदानीं पुनः प्रष्टुं सः आरभते। अग्रिममन्त्रं पश्यामः। अत्र किञ्चित् सङ्गतिः अस्ति। एकवारं सङ्गतिं पश्यामः। यद्यहं योग्यः प्रसन्नश्चास्मि भगवन् प्रसन्नश्चास्मि भगवन् मां प्रति यदि अहं योग्यः प्रसन्नश्चास्मि भगवन्। हे भगवन्, नचिकेताः वदन्नस्ति यमराजं प्रति, हे भगवन्, हे प्रभो, हे स्वामिन्, यदि अहं योग्यः अस्मि, भवान् एतत् सर्वं यत् वदन्नस्ति तया दृष्ट्या किम् अभिप्रेतं भवति? यत् अहम् एतत् ज्ञानं प्राप्तुं योग्यः अस्मि। यदि अहं योग्यः अस्मि, भवान् प्रसन्नश्चास्ति, पुनश्च भवान् अपि मयि प्रसन्नः अस्ति। अहं योग्यः अस्मि, भवान् प्रसन्नः अस्ति चेत् कृपया मम प्रश्नस्य संशयस्य निराकरणं यदस्ति तत् करोतु, तत् वदतु इति तस्य प्रार्थना। मन्त्रम् अन्यत्र धर्मादन्यत्राधर्मात् अन्यत्रास्मात् कृतात् अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तद्वद।
अन्यधर्मात् अन्यत्रास्मात् प्राकृतात् अन्यत्र भूताच्च प्रव्याच्च यत् तत् पश्यसि तद्वद। अन्यत्र धर्मात्, अन्यत्र अधर्मात्, अन्यत्र अस्मात् कृताकृतात्, अन्यत्र भूतात् च भव्यात् च यत् तत् पश्यसि तत् वद। अन्वयं पश्यामः। धर्मात् अन्यत्र, अधर्मात् अन्यत्र, अस्मात् कृताकृतात् अन्यत्र, भूताच्च भव्याच्च अन्यत्र, तत् यत् पश्यसि तत् वद इति अन्वयक्रमः। शब्दार्थः प्रतिपदम्। धर्मात् अन्यत्र इति। तो धर्मात् इत्युक्ते शास्त्रविहितात् इत्युक्ते शास्त्रेषु यत्किमपि उच्यते इति विधिः इति उच्यते। विधि उपदिष्ट शास्त्रीय कर्तव्यानि भवन्ति, तानि कर्तव्यानि धर्म्याणि अर्थात पालनीयानि भवन्ति। तो शास्त्राणि यत् वदन्ति, विधि निषेध रूप यत् किमपि शास्त्राणां कथनमस्ति, तस्मात् अर्थात तेभ्यः सर्वेभ्यः कर्मेभ्यः अन्यत्र, अन्यत्र इत्युक्ते अन्यदेव परमात्मतत्त्वम् इति। अधर्मात् यथा धर्मात् अन्यत्र तथैव अधर्माच्च अन्यत्र। तो अधर्मात् इत्युक्ते निषिद्ध, शास्त्र निषिद्ध यत् किमपि अस्ति तस्मादपि अन्यत्र। अस्मात् कृताकृताच्च, अस्मात्, अस्मात् कृताकृताच्च इत्युक्ते कृत अकृत, कृताकृत, कृतं च अकृतं च कृताकृतम्, एतस्मात् कृताकृतात्। कृतम् अकृतम् इत्युक्ते कृतम् इति कार्यम्, अकृतम् इति तस्य कारणं। तो कार्यकारणात् पृथक् इत्यर्थः। तो कृताकृतात् कार्यकारणात् अर्थात स्थूल सूक्ष्मं यदस्ति तस्मात्, तस्मात् स्थूल सूक्ष्मात् इति। अस्मात् कार्यकारणात् स्थूल सूक्ष्मात् पृथक् इति। अन्यत् भूताच्च, भूतात्, भूतात् अर्थात अतिक्रांतात् भूतकालात् इत्यर्थः। इत्युक्ते भूतकालात् अपि, भूतात् अपि, भव्याच्च भविष्यतः अपि, अन्यत् पृथक्, अन्यत्र अर्थात पृथक् एव। तत् यत् पश्यसि, पश्यति, तत् यत् इत्युक्ते पश्यसि, अत्र मध्यमपुरुषस्य तत् यत् पश्यसि, पश्यसि इत्युक्ते जानासि, तद् यत् आत्मतत्त्वं जानासि तत् वद, कथय, उपदेश इत्यर्थः। अर्थात प्रश्नमेव पुनः कथं स्मारयति। नचिकेताः यमराजं प्रति पुनः वदति, एतद् यत् आत्मतत्त्वमस्ति तत् आत्मतत्त्वं भवान् सम्यक्तया जानाति। सम्यक्तया जानाति इत्युक्ते मम प्रश्नः कः अस्ति? मम प्रश्नः एषः अस्ति, एतद् यत् आत्मतत्त्वम्, एतद्
धर्माच्च अधर्माच्च अन्यदेव अस्ति। अर्थात विधि प्रतिषेध रूप यत्किमपि शास्त्रैः उपदिश्यते यत्किमपि अस्ति इत्युक्ते यानि कर्माणि कृत्वा जनाः स्वर्गादि लोकान् सर्वान् अपि प्राप्नुवन्ति, सुखं समृद्धिं वैभवम् इच्छाः सर्वाः पूर्णाः भवन्ति, तद् यदस्ति एतत् सर्वमपि यत् प्राप्यते तत्तु ब्रह्म परमात्मा नैव, यतः तत्सर्वं नश्वरमस्ति। परमात्मनः विषये मया श्रुतमस्ति परमात्मा तु अविनाशी अस्ति, एतत् सर्वं तु विनाशी, अतः विनाशित्वात् परमात्मा एतस्मात् पृथगेव इति। एतत् पृथगेव इति मया श्रुतमस्ति, परन्तु अहं तु तथा स्वरूपतया न जानामि, परन्तु भवान् हे यमदेव भवान् तु स्वरूपतया सम्यक्तया सर्वं जानाति इति एकं। द्वितीयं, यथा धर्मादन्यत्र अधर्मादपि अन्यत्र, अर्थात न धर्मः न च अधर्मः धर्म अधर्मापेक्षया पृथगेव अस्ति आत्मा इति, तथैव अस्मात् कृताकृताच्च एतद् यत् किमपि स्थूलं सूक्ष्मं जगत् यदस्ति अथवा अव्यक्तं व्यक्तं यत् किमपि अस्ति, कार्यं कारणं यत् किमपि अस्ति, परमात्मा न तु कार्यमस्ति न च परमात्मा कारणमस्ति। अतः कार्यकारणादपि स्थूलसूक्ष्मादपि परमात्मा तु पृथगेव अस्ति, एतत् भवान् सम्यक्तया जानाति। मम एतस्मिन् विषये प्रश्नः अस्ति, कृपया मां बोधयतु इति। तथैव भूताच्च भव्याच्च, भूतम् अर्थात् यत्किमपि भूतकालमस्ति, भूतकालः भविष्यकालः मध्ये वर्तमानकालः अपि इति ज्ञातव्यः। अर्थात् भूत वर्तमान भविष्यच्च एतस्मादपि परमात्मा पृथक् अस्ति, अर्थात् परमात्मा कालादपि परे, कार्यकारणादपि परे, कर्मभ्यः कर्मफलेभ्यः अपि परे, अर्थात परमात्मा एतस्मात् सर्वस्मात् अपि परे अस्ति इति। एतद् यत् भवान् जानासि तत् कृपया मां बोधयतु, मां वदतु इति तात्पर्यं। शिष्टमेतस्य भाष्यसहितम् अर्थम् अनन्तरं पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः स्वामी। ओम एकं रविवासरस्य वर्गे मया उपस्थातुं न शक्यते। तद्दिने मम किञ्चित् अनिवार्यतया एकत्र गन्तव्यमस्ति। मम तस्मिन् समये एव फ्लैट् भवति, अन्यथा अहं करोमि स्म, परन्तु तस्मिन् समये एव फ्लैट् अस्ति। अतः एकं दिनम् अवकाशं स्थापयामि कृपया। धन्यवादः स्वामी। धन्यवादः स्वामी। धन्यवादः स्वामी जी। धन्यवादः। धन्यवादः स्वामीजी।